मुदा करेण पुस्तकं दधानमीशरूपिणं तथापरेण मुद्रिकां नमत्तमो विनाशिनीं कुसुम्भवाससावृतं विभूतिभासिफालकं नताघनाशने रतं नमामि शङ्करं गुरुं पराशरात्मजप्रियं पवित्रितक्षमातलं पुराणसारवेदिनं सनन्दनादिसेवितं प्रसन्नवक्त्रपङ्कजं प्रपन्नलोकरक्षकं प्रकाशिताद्वितीयतत्त्वमाश्रयामि देशिकं सुधांसुशेखरार्चकं सुधीन्द्रसेव्यपादुकं सुतादिमोहनाशकं सुशान्तिदान्तिदायकं समस्तवेदपारगं सहस्रसूर्यभासुरं समाहिताखिलेन्द्रियं सदा भजामि शङ्करं यमीन्द्रचक्रवर्तिनं यमादियोगवेदिनं यथार्थतत्त्वबोधकं यमान्तकात्मजार्चकं यमेव मुक्तिकाङ्क्षया समाश्रयन्ति सज्जनाः नमाम्यहं सदा गुरुं तमेव शङ्कराभिधम्। स्वबाल्य एव निर्भरं य आत्मनो दयालुतां दरिद्रविप्रमन्दिरे सुवर्णवृष्टिमानयन् प्रदर्श्य विस्मयाम्बुधौ न्यमज्जयत्समाञ्जनान् स एव शङ्करः सदा जगद्गुरुर्गतिर्मम। यदीयपुण्यजन्मना प्रसिद्धिमापकालटी यदीयशिष्यतां व्रजन् सतोटकोऽपि पप्रथे य एव सर्वदेहिनां विमुक्तिमार्गदर्शकः नराकृतिं सदाशिवं तमाश्रयामि सद्गुरुं। सनातनस्य वर्त्मनः सदैव पालनाय यः चतुर्दिशासु सन्मठान् चकारलोकविश्रुतान् विभाण्डकात्मजाश्रमादिसुस्थलेषु पावनान् तमेव लोकशङ्करं नमामि शङ्करं गुरुं। यदीयहस्तवारिजातसुप्रतिष्ठिता सती प्रसिद्धशृङ्गभूधरे सदा प्रशान्तिभासुरे स्वभक्तपालनव्रता विराजते हि शारदा सशङ्करः कृपानिधिः करोतु मामनेन सम्।